प्रणद्धं सखे मञ्जुलेऽत्यन्त शोणे मनोहारि लावण्य पीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्ता सदा मोदतं स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमाना क्वणत्किङ्किणी मेखला शोभमाना न सद्धेम पट्टेन विद्योतमाना कटिं भावये स्कन्दते दीप्यमाना पुलिन्देशकन्या घना भोगतुङ्गा तनालिङ्गनासक्त काश्मीररागम् नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागम् विधौ क्लुप्तदण्डान् स्वलीलाधृताण्डान् निरस्ते भशुण्डान् विषकालदण्डान् हतेन्द्रारिषण्डान् जगत्राणशौण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदा षण्मृगाङ्कायदस्यो समुद्यन्त एव स्थितात्सेक्षमन्तात् सदा पूर्णबिम्बाः कलाकैश्च हीनः तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैः सहंसानि चञ्चत् कटाक्षावलीभृङ्गसङ्गोज्वलानि सुधास्यन्ति बिम्बाधरानीशसूनो तवालोकये षण्मुखाम्बोरुहानि विशालेषु कर्णान्तदीर्घेष्वजस्रम् दयास्यन्दिषु द्वादशावीक्षणेषु मयीषत्कटाक्षः सकृत्पाततश्चेत् भवेत्ते दयाशीलकाना महानिः सुताङ्गोद्भवो मे शिजीवेति श्रद्धा जपन्मन्त्रमीशो मुदा जिघ्रतेयान् जगद्भारभृद्भ्यो जगन्नाथतेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिरामः चलत्कुण्डला श्रीलसद्गानभागः कटौ पीतवासाः करे चारुशक्ति पुरस्तान्ममास्तां पुरारेस्तनूजः